नमः सर्वेभ्यः। वयं सर्वेपि जानीमः डॉक्टर APJ अब्दुल् कलां महोदय, स्वामी विवेकानंद महोदय, धीरूभाई अंबानी महोदय, नरेंद्र मोदी महोदय एवं अनेके सन्ति स्वजीवने सफलतां प्राप्तवन्तः। एते सर्वेपि छात्रजीवनं क्रान्त्वा एव गतवन्तः। तर्हि एकेन छात्रेण स्वछात्रजीवने किं कुर्यात्, तस्य कानि कानि लक्षणानि भवेयुः इत्यस्मिन् विषये एकं सुभाषितं पठामः। काकचेष्टा बकोध्यानं, श्वाननिद्रा तथैव च, अल्पाहारी गृहत्यागी, विद्यार्थी पञ्चलक्षणम्। काकचेष्टा नाम काकः यथा चेष्टावान् भवति तथैव छात्रः अपि भवेत्। सर्वदा क्रियाशीलः भवेत्, परिश्रमजीवी च भवेत्। एतदेव तस्य अध्ययनार्थं सौकर्याय भवति। एवं च द्वितीयमस्ति बकोध्यानं नाम बकवध्यानं स्यात्। यथा बकः यावत्पर्यन्तं मीनं न गृह्णाति तावत्पर्यन्तं तस्य लक्ष्यं तत्रैव भवति, तथैव छात्रस्य स्वध्यानं निश्चितलक्ष्ये एव भवेत्। एवं तृतीयमस्ति श्वाननिद्रा नाम श्वानः नाम शुनकः। शुनकः यदा निद्राणवान् भवति तदा एकः लघुध्वनिः भवति चेदपि सः झटिति जागरूकः भवति। तथैव एकेन छात्रेण अपि जागरूकेन भाव्यम्। निद्रा विश्रान्तिनिमित्तं केवलं स्वीकरणीयं, न तु आदिनं निद्राकरणं। चतुर्थं लक्षणमस्ति अल्पाहारी नाम अल्पः आहारः स्वीकरणीयः। छात्रः अल्पम् आहारं स्वीकुर्यात्, नाम यावत् उदरनिमित्तम् अपेक्षते तावदेव सः खादेत्। यदि अधिकं भोजनं करोति तर्हि निद्रा आयाति, निद्रा आगच्छति चेत् अध्ययनं कर्तुं न शक्यते, एवम् आलस्यमपि आयाति, एकाग्रता अपि नश्यति। अतः सः छात्रः अल्पाहारी भवेत्। पञ्चममस्ति गृहत्यागी नाम गृहात् त्यागः भवेत्। छात्रः अध्ययनार्थं गृहात् दूरे भवेत्, यतोहि दूरे सर्वविधं सुखं प्राप्यते। तेन आलस्यं प्राप्य अध्ययनं कर्तुं न शक्नोति। अतः सुखं त्यक्त्वा अध्ययनार्थं दूरे भवेत्। एवं यदि एते पञ्चगुणाः छात्रः स्वजीवने अनुसरति तर्हि सः न केवलं विद्यावान् भवति, अपि तु आदर्शयुक्तः छात्रः अपि भवति। धन्यवादः। अग्रिमवीडियो मध्ये पुनः वयं मिलामः। राम राम।